तन्नो भवद्वन्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि उदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः श्रीक्षाम्यात्याश्यामः वर्णस्वरः मा प्रबलं सामसन्तानः इत्युक्तशीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवक्षसं अथादस्संहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वदीकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मं तावगासंहित इत्यादर्शते अथाकिलोकं पृथिवीपूर्वरूपं यौरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्तानम् अथादिज्यौतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतस्सन्तानम् इत्यदिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्तेवादुत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यदिज्यम् अथा विप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यदिप्रजम् अथाध्यात्मम् उत्तरागणपूर्वरूपम् उत्तरागणुरुत्तररूपम् वाक्सन्धिः दिक्पासन्धानम् इत्यध्यात्मम् इति मामहासंहिताः एवमेतामहासंहिता व्याख्याता वेदाः सन्धीयते प्रजया वसुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्गेण लोकेन यत्सन्ततां वृषभो विष्णुरूपः छन्दोऽभ्योऽमृता सम्बभूव समेन्द्रो मेधया कृणोद अमृतस्य देवधारणो भूयासं शरीरं मे विसर्जनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणकोशादि मेधयामि हितः सुधं मे गोपायाम् आपहजीवितन्वाना कुर्वाणा वीरमात्मनः वासावंसि मम पापस्य अन्नपाने सर्वदा ततो मे श्रियमावह गोमतां वसुभिः सह स्वाहा कामायन्त ब्रह्मचारिणः स्वाहा यशोदने धानि स्वाहा श्रेयान्वशानि स्वाहा तन्वावह प्रविधानि स्वाहा समावह प्रविश स्वाहा तस्मिन् सहस्रशाखे निपकाकं त्वयिवृते स्वाहा यथा प्रभटायन्ति यथा मासा अकर्जरम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा प्रतिलेषोऽसि प्रमावाहि प्रमापद्यस्वाम् भूसुभस्सु परिदिवा
तिस्रो व्याहृतयः तासामुपस्मैतां चतुर्थीं महातमस्य प्रवेदयते महैः तद्ब्रह्म स आत्मा अंगान्यन्या देवताः भूरिवा अयं लोकः भुवयत्यन्तरिक्षं सुवरित्यसौ लोकः महद्यादित्यः आदित्ये नवाम सर्वे महीयन्ते ओरितिवा भुवारिति वायुः सुवरित्यादित्यः महैति चन्द्रमाः चन्द्रमसः सर्वाणि ज्योतिवं विमहीयन्ते ओरितिवा भुवारिति सामानि सुवरित्यजो वंहि महैति ब्रह्म ब्रह्मणावाप सर्वे महीयन्ते ऊरिवै प्राणः उभयित्यमानः सुभरितिव्यानः महयित्यन्नो अन्येन वाप सर्वे प्राणा महीयन्ते तावा एकाशतशतचतुस्राः शतचतुस्रो व्याहृतयः कायो वेद ब्रह्म सर्वेस्मै देवा बलिमा वहन्ति येषोऽन्तर्हृदयमाकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तादृके केशस्तनिवापलम्बते सेन्द्रयोनिः यत्रासौखे शान्तो विवर्तते यावोग्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुवैति वायौ सुवरित्यादित्ये महैति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्तथो भवति आकाशशरीरं ब्रह्म सत्यात्मा प्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपासना पृथिव्यन्तरिक्षं ज्योतिषोऽन्तरदिशाः अग्निर्वायुरादित्य चन्द्रमा नक्षत्राणि आवोषधयो वनस्पतयथाकाश आत्मा इत्यतिभूतम् अथाध्यात्मं प्राणो विधान अभान उदानः समानः चक्षुश्रोत्रं मनोवाक्तक गुण्डग्स्नावास्ति मज्या एतदधिविशाय ऋषिरवोचत् कान्तं वा इदं सर्वं कान्तेनैव वां तग्प्रणोदीति ओमिति ब्रह्म ओमितीदं सर्वम् ओमित्येतदर्पृहत्वं वा श्रावयेत्याश्रावयन्ति ओमिति नामानि गायन्ति ॐ सोमिति सहस्राणि सगुंसन्ति ओमित्यध्वज्रप्रतिगृहं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमिदग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रभक्षन्नः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च तमच्च स्वाध्याय प्रवचने च समच्च स्वाध्याय प्रवचने च अग्नियच्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अनित्यश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजातिस्य स्वाध्याय प्रवचने च
सत्यमिति सत्यवसाराधीधरः तप इति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धितपः अगं दृष्टशिवेरिवाः कीर्तिभिष्टं गिरेरिवाः उत्तमविद्रो वादिनीव स्वमस्मि रविणगुन्दवस्ततं सुवेदा अमृतोक्षितः इति त्रिसङ्कोर्वेदानुवचनम् वेदमनुजाधान्योन्देवानुसमनुसास्ति सत्यव्रधा पर्वञ्जर मा प्रमदः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवदुर्गाभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि लोहितराणि यान्यस्माकं सुसरितानि तानि कयोवास्यानि लोहितराणि ये अस्मद्वया वंशो ब्राह्मणाः येषां वयासनेन प्रस्फुटितव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयम् श्रिया ध्येयम् प्रिया ध्येयम् प्रिया ध्येयम् संविधानिनः युक्ता आयुक्ता अलुक्षा धर्मगामानो यदा ते तत्र वक्तेरन् तदा तत्र वक्तेयाः अदाप्याज्ञादेशो ये तत्र ब्राह्मणाः सम्मर्शिनः युक्ता आयुक्ताः अलुक्षा धर्मगामाशु यदा ते तदेषु वर्तेरन् तदा देषु वर्तेराः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम्